अथोश्रीमद भागवत महापुराण तृतीय स्कंधे षष्ठोध्याय श्रीऋषिवाच श्रीऋषिवाच अथोश्रीमद भागवत महापुराण तृतीय स्कंधे षष्ठोध्याय श्रीऋषिवाच इति तासां सशक्तीनां सतीनां असमेत्तसा प्रसुप्तलोकतंत्राणां निशम्य गतिमीश्वरः श्रीऋषिवाच इति तासां सशक्तीनां सतीनां असमेतस प्रसुप्तलोकतंत्राणां निशम्य गतिमीश्वरः कालसंज्ञां तदा देवीं बिभ्रच्छक्ति मुरुक्रमः त्रयोविंशति तत्यानं गणं जुगपादाभिषत् सोऽनुप्रविष्टो भगवान् चेष्टारूपेण तंगनं भिन्नं संयोजयामासो सुप्तं कर्म प्रबोधन प्रबोधयन् प्रबुद्धकर्मा दैवेन त्रयोविंशतिकगणः प्रेरितो अजनयत् स्वाभिर्मात्राभिरधिपुरुषं परेण विशता स्वस्मिन् मात्राया विश्वश्रीगणः चुक्षोभ्यान्न अन्यमास्वाद्यो यस्मिन् लोकाश्चराचरः हिरण्मयः सपुरुषः सहस्रो परिवत्सरान् अंडोकोशो उपावा सप्सु सर्वो सत्तो बृंहितः सवै विश्वसृजं गर्भो दैवो कर्मात्मशक्तिमान् विभो विभो भाजात्मनात्मनमेकधा दशधा त्रिधा एषो हि अशेष सत्याना आत्मांशो परमात्मनः आद्यो अवतारो यत्रासौ भूतग्रामो विभावते एषो हि अशेष सत्यानम् आत्मांशः परमात्मनः आद्यो अवतारो यत्रासौ भूतग्रामो विभावते साध्यात्तः साधि दैवश्च साधिभूतो इति त्रिधा विराटो प्राणो दशो वेद एकधा हृदयेन च साधातो साधि दैवस्य साधिभूतो इति त्रिधा विराट प्राणो दशो वेद एकधा हृदयेन च स्मरन् विश्वसृजामि सौ विज्ञापितमधक्षजः विराजमतपत्सेन तेजस्वैषा बिभ्रत्वये स्मरन् विश्वसृजामि सौ विज्ञापितमधक्षजः विराजम् अतपत्सेन तेजस्वैधा तेजस्वैव तेजस्वैषा बिभ्रत्वये स्मरन् विश्वसृजामि सो विज्ञापितमधक्षजः विराजम् मतपत्सेन तेजस्यैषा बिभ्रत्वये अथो तस्याभितप्तस्य कतिधायतननानिह अथो तस्याभितप्तस्य कतिधायतननानिह निरभिदन्तो देवानां ताने मे गदतो शृणु तस्याग्निरस्यां निर्भिण्यं लोकोपालो अविशत्पदं वाचा संसेन वक्तव्यं जेनासौ प्रतिपद्यते निर्भिण्यं तालु वरुणो लोकपालो अविशद्हरेः जिह्वयांशेन च रसानं रसानो जयासो प्रतिपद्यते
Nirvinyam talu varuno loko palo avishad hare Jivayam seno cha rasana jayaso pratipadati Nirvinne asino nase vishnu ravi satam padam Granena angsena gandhasya pratipatir jatu bhavet Nirvinne akshini strashta lokopalo avishad vivaha Chakshusang seno rupanam pratipatir jatu bhavet Nirvinyanyanyaso charmani lokopalo anila avishad Pranena angsena sansparsham jenaso pratipadati Nirvinyanyansa Nirvinyanyasa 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 Charmani lokapalo avisha anil avishat Nirvinyanyasa Nirvinyanyasa Charmani lokapalo anilo avishat Pranena angsena sansparsham jenaso pratipadati Karno asyo nirvinyo dhishnam sam bibishur dishaha Shatrena angsena sabdasyo siddhim jena prapadati Tacham asyo vinirvinyam bibishur dhishnam oshadhi Angsena romavi kandum jairaso pratipadati Medram tasu nirvinyam shadhisnam ka upavishat. Reto sang seno jenaso anandam pratibadati. Gudam pangso nirvinyam mitro lokeso avishat. Payunang seno jenaso visargam pratibadati. Hasto asso nirvinyo indraha sa prati ravishat. Bartayang sena purusho jayavrittim prapadati. Padu asso binirvinyo lokesho vishnu ravishat. Gatya sang sena purusho jayaprapam prapadati. Buddhinchaso binirvinyam bhagisho dhishnamavishat. Bodhenang sena bodhyabhyam pratipattir jatu bhavit. Hidayanchaso nirvinyam chandrama dhishnamavishat. Manasang sena jenaso vikriyam pratipattati. Atmanancaso nirvinyam abhimano avishatpadam. Karmanang sena jenaso katabhyam pratipadati. Sattvancaso vinirvinyam mahano drishnam upavishat. Chittenang sena jenaso vijnanam pratipadati. Srishno rasho daur dhara padhyam kham navi rudapadato gunanam brittayo jesu prati ante suradayo Srishno rasho daur dhara padhyam kham navi rudapadato gunanam brittayo jesu Prati ante suradayuho Atyantikena satyena divam divaha prapidire Dharam rajaho sabhavena pranayo pranayo jecha tananu Tartiena sabhavena bhagavan abhimasritaha Tartiena, Tartiena, Savavena, Bhagavan Nabhi Masritaha, Uvayorantaraha Bhoma, Bhoma,
उभयोर अंतरः बोम जे रुद्ध पार्षदां घनः तार्तियेन स्वभावेन तार्तियेन स्वभावेन भगवन्नाभिमाश्रितः उभयोर अंतरं बोम जे रुद्रो पार्षदां घनः मुखतो अवर्ततो ब्रह्म पुरुषस्य कुरुद्वः यस्तु मुखत्वात् वर्णानां मुख्यो अभूत् ब्राह्मणो गुरुः मुखतो अवर्ततो ब्रह्म पुरुषस्य कुरुद्वः यस्तु उन्मुखत्वात् वर्णानां मुख्यो अभूत् ब्राह्मणो गुरुः वायु बाहुभ्यो अवर्ततो खत्रम बाहुभ्यो अवर्ततो खत्रम क्षत्रियस्तदनुव्रतः जो यातः स्त्रायते वर्णान पौरुषः कंटकक्षतात् विशो अवर्तन्तो तस्योर् विशो अवर्तन्त तस्वोर्वलोको वृत्ति करीर्विभो विशो अवर्तन्त तस्वोर्वलोको वृत्ति करीर्विभो विशो अवर्तन्त तस्वोर्वलोको वृत्ति करीर्विभो करीर्विभो वश्यः स्तदुद्भवो वार्तां नृणां यः समवर्तयत् पद्भ्याम भगवतो यज्ञे सुसुसा धर्म सिद्धये तस्याम यातो पुरा शूद्रो यद्वृत्त्वा तुष्यते हरिः एते वर्णः सधर्मेन जजन्ति स गुरुं हरिं श्रद्धयात्मो विशोध्वार्थं जज्जातः सहो वृत्तिभिः एते वर्णः सधर्मेन जजन्ति स्वगुरुं हरिं श्रद्धयात्मो विश्वोद्भार्थं जज्जातः सहो वृत्तिभिः एतत्खत्तोर्भगवतो दैवो कर्मात्मरूपिणः क श्रद्धधा एतत् खर्तोर भगवतो दैवो कर्मात्मरूपिणः क श्रद्धधाद् उपाकर्तुं जोगो माया बलोदयम् एते वर्णः सधर्मेण जजन्ति स्वां गुरुं हरिं एते वर्णः सधर्मेण जजन्ति स्वगुरुं हरिं श्रद्धयात्मो विशोद्भार्तं जज्जातः सहवृत्तिभिः एतत् खत्तोर भगवतो दैवो कर्मात्मरूपिणः कः श्रद्धधातु पाकर्तुं योगो माया बलोदयम् अथापि कीर्तयामि अंगो यथामति यथाश्रुतम् कीर्तिं हरे स्वाम स्वत्कर्तुं गिरिम अन्याभिधासतिम एकांतलाभं वचसो नुपुंसाम सुश्लोक मौलेर गुणो बादमाहु एकांतलाभं वचसो नुपुंसाम सुश्लोक मौलेर गुणो बादमाहु श्रुतेश्च विद्वद्भिरुपाकृतायां कथासुधायां उपसंप्रयोगम् एकांतलाभं वचसो नपुंसाम् सुश्लोक मौलेर गुणो वादमाहु श्रुतेश्च विद्वद्भिरुपाकृतायां कथासुधायां उपसंप्रयोगम्
आत्मनो अवसितो वत्सो महिमा कवीनादिना आत्मनो अवसित वत्सो महिमा कवीनादिना संवत्सरो सहस्रांते धिया जोगो विपक्षया अतो भागवती माया माहिनाम ओपि मोहिनी यत् स्वयं चात्मो वत्मात्मा न वेदो किमुता परे अतो भागवती माया माहिनाम ओपि मोहिनी यत् स्वयं चात्मो वत्मात्मा न वेदो किमुता परे यतो अप्राप्पो न वर्तन्तो वाचश्च मनसा सहो अहं चान्न इमे देवास्तस्मै भगवते नमः इति श्रीमद्भागवत महापुराणे परमहंसायां संहितायां वैयासिक्यां तृतीयस्कन्दे विदुरमैत्रेयो संवादे षष्ठोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां तृतीयस्कन्दे सप्तमोऽध्यायः श्री शुक उवाच एवं ब्रुवानां मैत्रेयं द्वैपायनो सुतो बुधः प्रणयन्निवो भारत्या विदुरः प्रत्यभासत श्री विदुर्वाचो ब्रह्मन् कथं भगवतो चिन्मात्रस्याविकारिणः लीलया वापि जुञ्जेरनो निर्गुणस्य गुणः क्रिया किरायाम उद्दमो अर्भस्य कामोश्चिक्रीष्यन्यतः शातः स्त्रिप्तस्य च कथं निवृतस्य सदान्नतः अश्राक्षीद भगवान विश्वं गुणो मय्यात्ममायया तया संस्थापयत्येतत् भूयोः प्रत्तोपि धास्यति अश्राक्षित भगवान विश्वं गुणो मय्यात्ममायया तया संस्थापयत्येतत् भूयोः प्रत्तोपि धास्यति देशतः कालतो जो असौ अवस्थातः देशतः कालतो जो असौ अवस्थातः शतो अन्नतः अविलुप्तावबोधात्मा स जुञ्जताजया कथं भगवान् एको एवैष सर्वक्षेत्रेषु अवस्थितः अमुषो दुर्भगत्वं वा क्लेशो वा कर्मभिक्कुतः एतस्मिन् मे मनो विद्वन् खिद्यति अज्ञानसङ्कटे तन्नः परानुदो विभो कस्मलं मानसं महत् श्री शुक उवाच सायित्वं चोदितो खत्रा श्री सुकवाचो सायित्वं चोदितः खत्रा तत्तो जिज्ञासुना मुनिः प्रत्याहो भगवद् चित्तः स्मयन्निव गतस्मयः श्रीमैत्रोवाच सेयं भगवतो माया जन्मैन विरुद्धति ईश्वरस्य विमुक्तस्य कार्पण्यमुतो बन्धनम् यदर्थेन विनामस्यो पुंसो आत्मविपर्ययः प्रतीयतो उपद्रष्टुः सशिरश्छेदनादिकः यदर्थेन विनामस्यो पुंसः आत्मविपर्ययः प्रतीयतो उपद्रष्टुः सशिरश्छेदनाधिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः
दृश्यते असन्नोपि द्रष्टुरात्मनो अनात्मनगुणः यथा जले चंद्रमसः यथा जले चंद्रमसः कंपादिस्तत्कृतो गुणः दृश्यते असन्नोपि दृश्यते असत्ोपि द्रष्टुरात्मनो अनात्मनगुणः सवै निवृत्तिधर्मेण सवै निवृत्तिधर्मेण वासुदेवानुकंपया भगवद्भक्तियोगेन तिरोधत्ते शनैर्हनैरिह सवै निवृत्तिधर्मेण वासुदेवानुकंपया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह जदिन्द्रियोपरामो अथो दृष्ट्वात्मनि परिहरो विलीयन्ते तदा क्लेशा संक्षुप्तस्येव कृष्णसः जदिन्द्रियोपरामो अथो दृष्ट्वात्मनि परिहरो विलीयन्ते तदा क्लेशा संतु संक्षुप्तस्य एव कृष्णसः अशेषो संक्लेश समं विधत्ते अशेषो संक्लेश समं विधत्ते गुणानुवाद सवनं मुरारे किंवा पुनस्तच्चरणारविन्द पराग सेवा रुतिरात्मलब्धा श्री विदुर्वाच संच्छिन्न संशयो मह्यं तवो सोक्तासिना विभो उभयत्रापि भगवन् मनो मे संप्रबोधावति संप्रधावति स्वाधु एतद् व्याहृतं स्वाध्ये त्वद्व्याहृतं स्वाधु एतद्व्याहृतं विद्यन् आत्ममायायनं हरेः स्वाधुएतद् व्याहृतं विद्यन् आत्ममायायनं हरेः अभात्ति अपार्थं निर्मूलं विश्वमूलं न यद्बहि यस्य मूढोत्तमो लोके यस्य बुद्धेः परं गतः तौ उभौ सुखो मेधेते क्लिश क्लिश क्लिश्यति अन्तरितो जनः यस्य मूढोत्तमो लोके यस्य मूढोत्तमो लोके यस्य बुद्धेः परं गतः तौ उभौ सुखम् एधेति क्लिश्यति अन्तरितो जनः यत् सेवया भगवतो कुटस्थस्य मधुद्दिशः रोतिरासो भवेत्तीव्रः पादयोर्व्यासनार्दनः यश्च मूढोत्तमो लोके यश्च बुद्धेः परं गतः तौ उभौ सुखमेधेते क्लिश्यति अन्तरितो जनः अर्थाभावं विनिश्चित्तो प्रतीतस्वापीनात्मनः तांशापि यस्मच्चरणो सेवया अहं परानुदे यत्सेवया भगवतो कुटस्थस्य मदुद्दिशः यत्सेवया भगवतो कुटस्थस्य मधुद्दिशः रतिरासो भवेत्तीव्रः पादयोर्व्यासनार्दनः दुरापाहि अल्पोतपसो सेवा वैकुण्ठपद्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः दुरापाहि अल्पतपसो सेवा वैकुण्ठपद्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सृष्ट्वाग्रे महदादीनि सविकाराणि अनुक्रमात् तेभ्यो विराजम् उद्धृत्तो तमनु प्राविशद्विभुः
श्रेष्ठाग्रे महदादीनि सविकाराणि अनुक्रमात् तेभ्यो विराजम् उद्धृत्तो तमनु प्राविशद् विभु जमाहुराद्यं पुरुषं सहस्रांग्री उरुबाहुकं जमाहुराद्यं पुरुषं सहस्रांग्री उरुबाहुकं यत्रो विश्वो इमे लोकः सविकासं त आसते यस्मिन् दशविदो प्राणः सेन्द्रियार्थेन्द्रियो त्रिवित् यस्मिन् दशविदो प्राणः यस्मिन् दशविदो प्राणः सेन्द्रियार्थेन्द्रियस्त्रिवित् यस्मिन् दशविदो प्राणः यस्मिन् दशविदो प्राणः सेन्द्रियार्थेन्द्रियस्त्रिवित् तयेरितो यतो वर्णहास्तत् विभूतिर्वदस्सन यस्मिन् जस्मिन् दशविदो प्राणः सेन्द्रियार्थेन्द्रियस्त्रिवित् तयेरितो यतो वर्णहास्तत् विभूतिर्वदस्सन यत्रो पुत्रैश्च पौत्रैश्च नत्रिभिः सहो गोत्रजै यत्रो पुत्रैश्च पौत्रैश्च नप्तिभिः सहो गोत्रजै प्रजाविचित्राकृतयो आसनो जाभिरिदं ततम् प्रजापतीनां सापतिश्च क्लवे कानो प्रजापतीन प्रजापतीनां सापतिश्च क्लवे कानो प्रजापतीन सर्गांश्चैवानु सर्गांश्च मनूनो मन्नंतराधिपान एतेषां ओपि वंशांश्च वंशानि अनुचरितानि च प्रजापतीनां सापतिश्च क्लपे कानो प्रजापतीन सर्गांश्चैवानु सर्गांश्च मनून मन्नंतराधिपान एतेषामोपि वंशांश्च वंशानि अनुचरितानि च उपरि अधश्च ये लोका भूमेर्मित्रात्मजा सति उपरि अधश्च ये लोका भूमेर्मित्रात्मजा सति तेषां संस्थां प्रमाणञ्च भूर्लोकस्य च वर्णयो तिर्यङ् मानुषो देवानां सरीसृपपतत्रीणां वदो नः सर्गो संबुह्यं गार्भोश्चेदद्विजोद्विधाम् तिर्यङ् मानुषो देवानां सरीसृपपतत्रीणां वदो नः सर्गो संबुह्यं गार्होश्चेदद्विजोद्भिधाम् तिर्यङ् मानुषो देवानां सरीसृपपतत्रीणां वदो नः सर्गोषं बुहं गार्भोश्चेदादिजद्भिदां तिर्यङ् मनुष्ये तिर्यङ् मनुष्यदेवानां तिर्यङ् मनुष्यदेवानां सरीसृपपतत्रीणां वदो नः सर्गोषं बुहं गर्भश्चेदद्विजोद्भिधाम् गुणावतारैर्विश्वस्य सर्गोस्थितप्रयाश्रयं सृजतः श्रीनिवासस्य व्याचक्षोदारविक्रमं गुणावतारैर्विश्वस्य
स्वर्गस्थितप्पयाश्रयम् श्रीजतो श्रीनिवासस्य वाचक्षु उदार विक्रमम् वर्णाश्रमो विभागांश्च रूपशीलो स्वभावतः ऋषीणां जन्मकर्माणि देवस्य च विकर्षणम् यज्ञस्य च वितानानि योगस्य च पतः प्रभु नैष्कर्मस्य च सांख्यस्य तन्त्रं वा भगवत्स्मृतम् यज्ञस्य च वितानानि यज्ञस्य च पतः प्रभु निष्कर्म अस्यो च संख्यस्य तन्त्रं वा भगवत्स्मृतम् यज्ञस्य च वितानानि योगस्य च पतः प्रभु निष्कर्मस्य च सांख्यस्य तन्त्रं वा भगवत्स्मृतम् यज्ञस्य च वितानानि योगस्य च पतः प्रभु निष्कर्मस्य च सांख्यस्य तन्त्रं वा भगवत्स्मृतम् पाषण्डो पथो वैषम्यं प्रतिलोमो निवेशनं जीवस्य गतयो याश्च यावतीर्गुणकर्मजः धर्मार्थकाममोक्षानां निमित्तानि अविरोधतः वार्ताया दण्डनीतिश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च गृहो नक्षत्रताराणां कलावयवसंस्थितं दानस्य तपसो वापि यश्चेष्टा पूर्तयो फलं प्रवासस्यो यो धर्मो यश्च पुंसो उतार्पदः धर्मार्थो काममोक्षानां निमित्तानि अविरोधतः वार्ताया दण्डो नीतिश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च गृहो नक्षत्रोताराणां कालावयवो संस्थितिम् दानस्य तपसो वापि यच्चेष्टा पूर्तयो फलं प्रवासस्तस्यो यो धर्मो यश्च पुंसो उतापदः येनो वा भगवान् तुष्येद् धर्मो योनिर्जनादनः येनो वा भगवान् तुष्येद् जेनो वा भगवान् तुष्येत् धर्मजोनिर्जनार्दनः सं प्रसीदति वा येषाम् एतद् आख्याहि मे अनग अनुव्रतानां शिष्यानां पुत्राणाञ्च द्विजोत्तम अनापृष्टमोऽपि ब्रयुर्गुरवो दीनवत्सलः तत्यानां भगवान् तेषां कतिधा प्रतिसंप्रमः तत्यानां भगवान् तेषां कतिधा प्रतिसंप्रमः तत्यानां भगवान् तेषां कतिधा प्रतिसंप्रमः तत्रेमं का उपासीरणो का कौशु इदाननुसेरते तत्यानां भगवान् तेषां कतिधा प्रतिसंप्रमः तत्रेमं क उपासीरण क स्विद् अनुसेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च
Jnananca nirgamam yatyat guru shishyo prayojanam nimitvani cha tasyeha praktyani anago surivihi svato jnanam kutoho pungsam bhaktir vairagame vacha etano me prichataho prasnana harihe karma viditsaya etano me prichataho prasnana harihe karma viditsaya bruhi me agnyaso mitratvad ajaya nashta chakshusaha sarve vedascha jagyasya tapo danani chanagho jivabhayo pradanasso na kurvirano kalamapi. Si sukvacha sa ityam apristo purana kalpoho kuru pradhane na muni pradhana prabhriddha harsho bhagavat kathayam sancho dhitastvam prahasan nibaha. Si sukvacha sa ityam apristo purana kalpoho kuru pradhane na muni pradhana prabhriddha harsho bhagavat kathayam sanchoditahastvam prahasan nibaho iti simad bhagavad mahaprani paramhansa sangitayam vaya sikyam titya skande vidura maitreya sangvadi saptamo adhyaya samaptah atho simad bhagavad mahaprani titya skande ashtama adhyaya Srimaitra vacho satsevaniyo vatapurvamsho jallokopalo bhagavat pradhanah satsevaniyo vatapurvamsho jallokopalo bhagavat pradhanah babhu bithe hajito kirti malam pade pade natunayasi abhiknam satsevaniyo vato purovamso jallo kopalo bhagavat pradana babhu bithe hajito kirtir malam padi padi natunayasya natunayasya vikhinam simatravacho satsevaniyo vato purovamso simatravacho satsevaniyo vato purovamso jallokopalo bhagavat pradhana babhu bithe hajito kirtimalam pade pade natunayasi abhiknam so aham ninam khullo sukhayo dukhyam mahadagatanam viraram tasyo so aham ninam khullo sukhayo so aham ninam khullo sukhayo dukhyam mahadogatanam viramayatasyo so aham ninam khullo sukhayo dukhyam mahadogatanam viramayatasyo pavartaye bhagavatam puranam jadahu shakshad bhagavan rishibhyo asinam urbyam bhagavantam adyam sankarsanam deva makunta satyam vidit savahastatto mataho parasya kumaramukhya munayo anna prichyan Swami Vadhishnam Bahumanayantam Yadvasu Devabhidhama Mananti Pratyak Dhritakshambu Yokosho Mishat Unmilayantam Vibudho Dayayo Swardhunyadroir Sajata Kalapai Rupas Prishantas Charano Pudhanam Padmam yad charanti ahiraj kanyaha saprema nana balivir barathaha. Muhur grananto bachasan ragas khalat
पदेन अस्त्रकृतानि तजज्ञ मुहुर्गृणन्तो वचसानुरागस्खलत्पदेन अस्त्रकृतानि तजज्ञ किरीटो साहस्रो मुनिप्रवीको प्रवीको पद्दोतीतोद्दामफना सहस्रम् मुहुर्गृणन्तो वचसानुरागस्खलत्पदेर् नासो कृतानि तजज्ञा मुहुर्गृणन्तो वचसानुरागोस्खलत्पदेर्नासो कृतानि तजज्ञः किरीटो सहस्रमणिप्रवीको प्रद्योतीतोद्दामोफना सहस्रम् प्रक्तं कीलैतद् भगवत्तमेन प्रक्तं कीलैतद् भगवत्तमेन निवृत्त धर्माभिरताय तेन सनत्कुमाराय सचाहो पृष्ठ सांख्यायनायंग्यो धृतो वृताय प्रक्तं कीलैतद् भगवत्तमेन निवृत्त धर्माभिरताय तेन सनत्कुमाराय सचाहो पृष्ठ सांख्यायनायंग्यो धृतव्रतायो सांख्यायनः परमहंसमुक्षो विवक्षमानो भगवद्विभूतिः जगादोसो अस्मद् गुरोवे अन्वितायो पराशरायाथो बृहस्पतिश्च प्रोवाचो मह्यं स दयालुरुक्तो मुनिः पुलस्तेन पुराणमाद्यं स्वहं तवैतद् कथयामि वत्सो श्रद्धालवे नित्यमनोवृतायो प्रोवाचो मह्यं स दयालुरुक्तो मुनिः पुलस्तेन पुराणमाद्यं सो अहम् तवैत्वाद् कथयामि वत्सो श्रद्धालवे नित्यमनोवृतायो उदाप्लुतं विश्वमिदं तदाशिद् जन्निद्रया अमिलितद्दृग्नमीलयत् उदाप्लुतं विश्वमिदं तदाशिद् जन्निद्राया अमिलित्वद्दृग्नमीलयत् उदाप्लुतं विश्वमिदं तदासीत् जन्निद्रायाः निद्रायामिलितद्रिक् नमीलयत् अहिन्द्रतल्पे अधिशयानो एकः कृतक्षणः स्वात्मरतो निरीह सोऽन्तः शरीरे अर्पितो भूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयमानः सोऽन्तः शरीरे अर्पितो भूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयानः उवासो तस्मिन् सलिले पदेष्वे यथा नलो दारुनिरुद्धवीर्यः चतुर्युगानाञ्च सहस्रमप्सु स्नपन् सयोदीरितया सशक्त्या चतुर्युगानाञ्च सहस्रमप्सु स्वपन् सयोदीरितया सशक्त्या कालक्षयासादितकर्मतन्त्रो लोकान अपि तानो ददृशे स्वदेहे चतुर्युगानाञ्च सहस्रमप्सु स्मपन् सयोदीरितया सशक्ता कालक्षया साधितकर्मतन्त्रो लोकानो पितानो ददृशे स्वदेहे तस्यार्थो सुख्याभिनिविष्टो दृष्टेरन्तर्गतोर्अर्थो रजसा तनियान
तस्यार्थो सुख्याभी निविष्टो दृष्टेर अंतर्गतो अर्थो रजसा तनीयानो गुणेन कालानुगतेन विद्या सूर्यं स्तदाभिद्धतो नाभिदेशात् तस्यार्थो सुक्षाभी निविष्ट दृष्टेर अंतर्गतवर्थो रजसा तनीयानो गुणेन कालानुगतेन विद्या सूर्यं स्तदाभिद्धतो नाभिदेशात् सपद्मकोशः सहसोदतिष्ठात् कालेन कर्म प्रतिबोधनेन सरोचिसा तत्सलिलं विशालं विद्योतयन्नर्को इवात्मयोनिः सपद्मकोशः सहसोदतिष्ठात् कालेन कर्म प्रतिबोधनेन सरोचिसा तत्सलिलं विशालं विद्योतयन्नर्को इवात्मयोनिः तल्लोकपद्मं स उ एव विष्णुः प्राविभीषत् सर्वगुणावभासं तस्मिन् स्वयं वेदो मयो विधाता स्वयं भुवं जं स्म वदन्ति सो अभूत् तल्लोकपद्मं स उ एव विष्णुः प्राविभीषत् सर्वगुणावभासं तल्लोकपद्मं स उ एव विष्णुः प्राविभीषत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयं भुवं जं स्म वदन्ति सो अभूत् तस्यां स चाम्भोर्हो कर्णिकायाम् अवस्थितलोकम् अपश्यमानः तस्यां स चाम्भोरुहो कर्णिकायाम् तस्यां स चाम्भोरुहो कर्णिकायाम् अवस्थितो लोकमपश्यमानः परिक्रमं बम्नी निवृत्तनेत्तोश्चत्तारि लेवे अनु दिशं मुखानि तस्माद् जुगन्तो शशानाबघूर्णो जलोर्मीर्चक्रात् सलिलाद् बिडूढम् अपसृतः कञ्जमो लोकतत्यम् नात्मनं मध्याभिद् आदिदेवः तस्माद् युगान्तो ससनावगुर्णो जलोर्मिचक्रात् सलिलात् विरूढम् अपाश्रितः कञ्जमो लोकतत्यं नात्मनं मध्याभिददादिदेवः अपाश्रितः कञ्जमो लोकतत्यं नात्मनं मध्याभिददादिदेवः तस्माद् युगान्तो ससनावगुर्णो जलोर्मिचक्रात् सलिलात् विरूढम् अपाश्रितः कञ्जमो लोकतत्यं नात्मनं मध्याभिददादिदेवः क एषो जो असौ अहम् अब्ज पृष्ठे एतत् कुतो वा अब्जम् अनन्यद् अप्सु क एषो जो असौ अहम् अब्ज पृष्ठे एतत् कुतो वा अब्जम् अनन्यद् अप्सु अस्ति हि अधस्तादिहो किञ्चिन्नैतत् अधिष्ठितम् यत्रो सतानुभाव्यं क एषो ज असो अहम् अब्ज पृष्ठे एतत् कुतो वाब्जमनन्नदप्सु अस्ति हि अधस्तादिहो किञ्चन्नैतद् अधिष्ठितं यत्रो सतानुभाव्यं स इत्थम् उद्वीक्षो
तदब्जो नालो नाड़ी भीड़ अंतर जलमा विवेश नारबागतोस्ताद खरनाल नाल नाभिम विचिन्वांस्ताद तद अविंदतोत्या अविंदतायह सायित्वं उद्विक्षो सायित्वं उद्विक्षो सायित्वं उद्विक्षो तदब्जो नालो नाड़ी भीड़ अंतोर जलमा विवेश नारवाग गतो स्तत्खर नालो नाल नाभिम विचिन्मंस्ताद अविंदत अजो सायित्वं उद्विक्षो तदब्जो नालो नाड़ी भीड़ अंतोर जलमा विवेश नारवाग गतो स्तत्खरनाल नाल नाभिम विचिन्मांस्ताद अविन्दताजह तमसि अपारे विदुरात्मसर्गम विचिन्वतु अभूत् सुमहं स्त्रिनेमिहि तमसि अपारे विदुरात्मसर्गम विचिन्वतु अभूत् सुमहं स्त्रिनेमिहि जो देहो भायां भयं मीयमानः तमसि अपारे विदुरात्मो सर्गम विचिन्वतु अभूसुमहां स्त्रिनेमिहि जो देहो भायां भयं मीरयाणः परिक्षिणोति आयुरजस्य हेतिः ततो निवृत्तो अप्रतिलब्ध कामः सधिष्णम आश्वाद्यो पुनः सदेवः शनैर्जित सासो निवृत्त चित्तो न्यासीदद् आडूढ समाधि योगः ततो निवृत्तो अप्रतिलब्ध कामः ततो निवृत्तो अप्रतिलब्ध कामः सधिष्णम आश्वाद्यो पुनः सदेवः शनैर्जितो शासो निवृत्त चित्तो नशीदद् आडूढ़ समाधि योगः कालेन सो अजः पुरुषायुषावि प्रवृत्त योगेन विडूढ़ बोधः कालेन सो अयः पुरुषायुषाभि प्रवृत्त योगेन विडुडो बोधः स्वयं तदंतर्हृदये अवभातम् अपश्यताम् अपश्यतो जन्मपूर्वम् मृलालो गौरायतो शेषभोगपर्यांको एकं पुरुषं शयानम् मृलालो गौरायतो शेषभोगपर्यांक एकां पुरुषं शयानं मृलालो गौरायतो शेषभोगपर्यांक एकां पुरुषं शयानं फनातो पत्रायुतो मूर्धो रत्नोद्युतिर् हतोध्यान्तो जुगान्ततो ये मृलालो गौरायतो शेषभोगपर्यांको एकं पुरुषं शयानं फनात् पत्रायुतो मूर्धो रत्नद्युतिर् हतो ध्यान्तो युगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाद्रहे संध्याबभ्रो निवेरु रुरुक ममूर्धः प्रेक्षां क्षिपन्तं हरितोपलाद्रे संध्याबभ्रो निवेरु रुरुक ममूर्धः रत्नो दधारो शोधि सोमनस्य अवनज अवनस्रजो बेनु भुजांग्रि पांग्रे प्रेक्षां क्षिपन्तं हरितोपलाद्रेः संधावभ्रो
निवेरुरुक्ममूर्ध रत्नो दधारौषधी सौमनस्य वनस्रजो वेणु भुजांघ्री पांघ्रे आयामतो विस्तरतो समान देहेन लोकत्रयो संग्रहेण विचित्रो विचित्रो दिव्याभरणां सुकानं कृतो श्रियापाश्रितो वेशदेहं आयामतो विस्तरतो सौमानो देहेन लोकत्रयो संग्रहेण विचित्रो दिव्याभरणां सुकानं कितो श्रियापाश्रितो वेशदेहं पुंसां सकामायो विविक्तमार्गैर्रभ्यर्चतां कामोधुघाङ्घ्रिपद्मं पुंसां सकामायो विविक्तमार्गैर्रभ्यर्चतां कामोधुघाङ्घ्रिपद्मं पदर्शयन्तं कृपया नखेन्द्रो मयूखो भिन्यांगुलिश्चारुपत्रम् मुखेन लोकार्ती हरस्मितेन परिस्फुरत कुंडलमंडितेन श्रोणायितेनाधरबिंबभासा प्रत्यर्हयन्तं सुनसेन सुप्रभा कदम्ब किञ्जलकपिसङ्गवाससा सालङ्कृतं मेखलया नितम्बे हारेण चान्तर्धनेन वत्सो शिवत्स वक्षः स्थलवल्लभेन परार्धो केयुरो मुनिप्रवेक पर्यहस्तद्दुर्दण्डो सहस्रशाखं परार्धो केयुरो मुनिप्रवेक परार्धो केयुरो मुनिप्रवेक पर्यहस्तद्दुर्दण्डो सहस्रशाखं अव्याक्तमूलं भवनाङ्घ्रिपेन्द्रो महेन्द्रो भोगैरधि वीतबलसम् परार्धो केयुरो मुनिप्रवेक पर्यहस्तद्दुर्दण्डो सहस्रशाखं परार्धो केयुरो मुनिप्रवेक पर्यहस्तद्दुर्दण्डो सहस्रशाखं परार्धो केयुरो मुनिप्रवेक परार्धो केयुरो मुनिप्रवेक पर्यहस्तोर्दण्डो सहस्रशाखं परार्धो केयुरो मुनिप्रवेक पर्यहस्तद्दुर्दण्डो सहस्रशाखं अव्याक्तमूलं भुवनाङ्घ्रिपेन्द्रो महेन्द्रभोगै रधिबीतो वलोषं चराचरौको भगवन्महेन्द्रम् चराचरौको भगवन्महेन्द्रं महेन्द्रबन्धुं सलिलोपगूढं किरीटो सहस्र हिरण्यशृङ्गो माविर्भवाद कौस्तुभो रत्नगर्भं चराचरौको भगवन्महेन्द्रम् महेन्द्रबन्धुं सलिलोपगूढं किरीटो सहस्र हिरण्य श्रृङ्गम् आविर्भवत्कौस्तुभो रत्नगर्भं चराचरौको भगवद्महेन्द्रं महेन्द्रबन्धुं सलिलोपगूढं किरीटो सहस्र हिरण्य श्रृङ्गम् आविर्भवत्कौस्तुभो रत्नगर्भम् निवीतो ममनायम्
निबीतो निबीतो ममनायम मधुव्रतो श्रिया निबीतो ममनायम मधुव्रतो श्रिया स्वाकीर्ति मैया वनमालया हरिम सूर्येन्दु बाह्याग्नि अगमं त्रिधामभि परिक्रमत् प्रधानो प्रधानो निकोईर्दुरासदं निबीतं अम्नाय मधु व्रतो श्रिया स्वकीर्तिमर्या वनमालया हरिं सूर्येन्दु बाह्याग्नि अगमं त्रिधामभि परिक्रमत् प्रधानो प्रधानि प्रधानिकोर दुरासदम तर्हि एव तन्नाभि सरोहो सरोजम तर्हि एव तन्नाभि सरो सरोय सरोयम तर्हि एव तन्नाभि सरोहो सरोयम आत्मानं अम्बो शशनं वियच्च ददर्शदेवो जगतो विधाता नातहो परं लोको विसर्गदिष्टिः तर्हि एव तन्नाभि सरोहो सरोयम आत्मानं अम्बो शशनं वियच्च ददर्शो देवो जगतो विधाता नातहो परम लोको विसर्ग दृष्टिः सकर्म बीजं रजोसो परक्तः प्रजाय प्रजाः शिशिक्षन् यदेव दृष्ट्वा सकर्म बीजं रजोसो परक्तः प्रजाः शिशिक्षन् यदेव दृष्ट्वा अस्तो अन्तो अन्तोर्दिशर्गाभिमुखस्तमिड्यमव्यक्तवत्मन्यभिमभिवेशितात्मा सकर्मबीजं रजसोपरक्तः प्रजाः शिशिक्षयन्यदेव दृष्ट्वा अस्तौद विसर्गाभिमुखः हस्तम् इड्यम् अव्यक्तवत्मनि अभिवेशितात्मा सकर्मबीजं रजसोपरक्तः प्रजाः शिशिक्षयन्यदेव दृष्ट्वा अन्तौ विसर्गाभिमुखः हस्तम् इड्यम् अव्यक्तवत्मन्य अभीन अभिवेशितात्मा सकर्म बीजं रजसोपरक्तः प्रजाः शिशिक्षयन् यदेव दृष्ट्वा अन्तौ उद्दिसर्गाभिमुखः स्तमिड्यम् अव्याक्तवत्मनि अभिवेशितात्मा इति श्रीमद्भागवते महापुराणे परमहंसायां संहितायां वैयासिक्यां तृतीय स्कंदे विदुर मैत्रेय संवादे भगवत दर्शन अष्टमोध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे तृतीय स्कंदे नवमोध्यायः श्री ब्रह्मवाच ज्ञातो ओषी मे अद्दो सुचिरा ननु देहभायम् न ज्ञायते भगवतो गतिरिति अवद्यम् ज्ञातो असीमे अद्दो सुचिरान्ननु श्री ब्रह्मवाच ज्ञातो असीमे अद्दो सुचिरान्ननु देहभायम् न ज्ञायते भगवतो गतिरिति अवद्यम् श्री ब्रह्मवाच ज्ञातो असीमे अद्दो सुचिरान्ननु देहभायम् न ज्ञायते भगवतो गतिरिति अवद्यम् नान्यतदस्ति भगवन् अपि तन्नो शुद्धं मया गुण व्यतिकराद् जदुरुर्विभासि रूपं तदेतदवबोधो रसोदयेन रूपं तदेतदवबोधरसोदयेन
शश्यत् निवृत्त तमसो सदनो गृहायो आदो गृहीतम अवतार सतई कबीयम आदो गृहीतम अवतार सतई कबीयम जन्ना विपद्म भवनाद अहोमा विरास अहोमा विरासम आदो गृहीतम अवतार सतई कबीयम जन्ना विपद्म भवनाद अहोमा विरासम नातहो परम परम यद भवतो सरूपम आनंदमात्रम अविकल्पम अविद्वर्षः पश्यामि विश्वसृजोमेकम् अविश्वमात्मन पश्यामि विश्वसृजोमेकम् अविश्वमात्मन भूतेन्द्रियात्मकम् मदस्तो उपाश्रितोऽस्मि तद्वाइदं भवनमंगलो मंगलायो तद्वाइदं भवनमंगलमंगलायो तद्वाइदं भवनमंगलो मंगलायो तद्वाइदं भवनमंगलमंगलायो ध्याने स्मनो दर्शितं त उपासकानं तस्मै नमो भगवते अनुविधेम तुभ्यां जो अनाद्रितो नरोक भागभीरसत्प्रसंगै जेतु तदीयो चरणाम्बुजो कोशगंध्यम जेतु तदीयो चरणाम्बुजो कोशगंध्यम जिघ्रन्ति कर्णो विवरै श्रुति वातनीतम भक्त्या गृहीत चरणो परायया च तेषां नापैषे नाथो हृदयाम्बुरुहात् सपुंसाम् तावद् भयं द्रवीण देहो सुहित निमित्तम् तावद् भयं द्रवीण देहो सुहित निमित्तम् शोको स्पृहा परिभवो विपुलश्च लोभः तावद् ममो इति असद् अवग्रहो आर्तिमूलम् जावन्नोति अंग्रिमवयं प्रवृणीत लोकः दैवेन ते हतो धियो भवतो प्रसंज्ञात् सर्वाशुभोपशमनाद् विमुखेन्द्रियाजे दैवेन ते हतो धियो भगवतो प्रसंज्ञात् दैवेन ते हतो धियो भवतो प्रसंज्ञात् सर्वाशुभोपशमनाद् विमुखेन्द्रियाजे कुर्वन्ति कामो सुखो लेशो लवायदीना लोभाभिभूतमनो अकुशलानि शश्यत् दैवेन ते हतधियो भवतो प्रसंज्ञात् सर्वाशुभोपशमनाद् विमुखेन्द्रियाजे कुर्वन्ति कामो सुखो लेशो लवायदीना लोभाभिभूत मनसो कुशला निशस्यत् खुत्तीटो त्रिधातु भीरिमा मुहुरार्दमानः शीतोष्णवात वर्षैरितरेतराच्च कामाग्नीनाच्युतोरुषा च सुदुर्भरेण शङ्पश्वतो मनो उरुक्रम सीदते मे यावद् पृथक् पृथकत्वम् इदमात्मनो यावत् पृथकत्वम् इदमात्मनो इन्द्रियार्थो मायाबलं भगवतो जनो ईश पश्येत् तावन्न संस्कृतिरसौ प्रति संक्रमेत वार्थ्वापि दुःखो निवहं वहति क्रियार्था यावत् पृथकत्वमिदमात्मनो इन्द्रियार्थो मया बलं भगवतो जनो ईश पश्येत् तावन्न संस्थितिरसौ प्रति संक्रमेत व्यार्थापि दुःख निवहं वहति क्रियार्था
अहम अप्रियार्थ करना निशयाना नाना मनोरथो धिया क्षण भग्न निद्रा दैवाहतार्थ रचना ऋचयो ओपि देवा यस्मात् प्रसंग विमुखा यो संसरन्ति अहम अप्रीतार्थ करना निशयाना नाना मनोरथो धिया क्षण भग्न निद्रा दैवाहतार्थ रचना ऋषयो पिदेव युष्माद प्रसंग विमुखा इह संसरन्ति त्वं भक्ति योग परिभावित हसित सरोज आससे शतिक्षित पथनुनाथ पुंसम जद जद धिया तुर्गाय विभावयन्ति तत्तद बपुः प्रणयसे सदनो गृहाय त्वं त्वं भक्ति योग परिभावित हित सरोज आससे श्रुतिक्षित पथनुनाथ पुंसम यद यद धिया तुर्गाय विभावयन्ति तत्तद बपुः प्रणयसे सदनो गृहाय नाति प्रसीदति यथोपोची उपोचितो उपोचारिराराधित सुरगणैर्हृदि बद्ध कामै नाति प्रसीदति तथोपचितो उपोचारैराराधितः सुरगणैर्हृदिबद्धकामै यत्सर्वभूतो दयया सदलभ्य यैको नानाजनेष्वभिहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरद्धराद्वैर्धनेन चोग्रो तपसा परिचर्यया च आराधनं भगवतो स्तवो सत्क्रियार्थो धर्मो अर्पितो कर्हि चित् म्रियते न यत्र शशाद स्वरूपं महसैव निपीत भेदो मोहायो बोधधीषणायो नमः परस्मै सत्साद स्वरूपं महस्वैव निपीत भेद मोहायो बोधधीशाय नमः परस्मै सत्साद स्वरूपं महस्वैव सत्साद सत्साद स्वरूपं महस्वैव सत्साद स्वरूपं अहोस्वैव निपीत भेद मोहायो बोधोधीशनायो नमः परस्मै विश्वत भव स्थिति लयेषु निमित्त लीला रासायो ते नमः इदं चक्रिमेश्वरायो जस्यावतारो गुणकर्मो विडम्बनानि नामानि जे असु विगमे विवसा गृह्णन्ति जस्यावतारो गुणकर्मो विडम्बनानि नामानि जे असु विगमे विवसा गृह्णन्ति ते अनेक जन्म समलं सहसै वहित्वा संजान्ति अपावृतो मृतं तमाजं प्रपद्ये जो वा अहं च गिरिशस्य विभुः स्वयं च स्थित्वद्भव प्रलय हि तव आत्ममूलम् जो वा अहं च गिरिशस्य विभुः स्वयं च स्थित्वद्भव प्रलय प्रलय हि तव आत्ममूलम् भित्त्वा त्रिपाद बवृधो एको उरु प्रभो उरु प्रणो पुरो प्रभो पुरोः तस्मै नमः भगवते भवनोद्रुमायो जो वा अहं च गिरिशस्य विभुः स्वयं च स्थित्वद्भवो प्रलय हे तव आत्ममूलं भित्त्वा त्रिपादो बवृध एको उरु प्रभो उरु प्रणोः तस्मै नमः भगवते भुवनोद्रुमायो जो वा अहं च गिरिशस्य विभुः स्वयं च स्थित्वद्भव प्रलय हे तव आत्ममूलं भित्त्वा त्रिपादबभृदो एको उरु प्ररोहो तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्म निरतो कुशले प्रमत्तः कर्मन्यायं तदुदिते भवदर्चने से यस्तावदसो बलवानी हो जीवितासं
सद्योश्चिनत्पि अनिमिषायो नमोस्तु तस्मै यस्माद् विभेमि अहमोपि दीपरार्धजिष्णम् अध्यासीतः सकललोको नमस्कृतं यत् जस्माद् विभेमि अहम् अपि दीपरार्धधिष्णम् अध्यासितः सकलो लोको नमस्कृतं यत् तेपे तपो बहु सबो अवरुरुत् समान तस्मै नमो भगवते अधीमखायतोभ्याम् तिर्यांग मनुष्यो विबुधादिषु जीवो जनीषु आत्मेच्छयात्मकृतो सेतु परिप्सयाय रेमे निरस्त विषयोपि अवरुद्ध देहो तस्मै नमो भगवते पुरुषोत्तमाय यो अविद्यायानोपहतोपि दशार्धा वृत्वा निद्रां मुबाहो जठरी कृतो लोको यात्रः जो अविद्यायां मनुपोहतो ओपि दशार्धवित्वा जो अविद्यायानुपोहतो योपि जो अविद्यायानुपोहतो योपि दशार्धवित्ता निद्रामुबाहु जठरी कृतलोक यात्रः अन्तर्जले अहि कशिपु स्पर्शानुकूलम् भीमोर्मिमालिनी जनस्य सुखं बिभ्रन्नन जन्नाभिपद्मभवनाद् अहम् आसमिद्य लोकत्रयोपकरणो जदनुगृहेण जन्नाभिपद्मभवनाद् अहम् आसमिद्य लोकत्रयोपकरणो जदनुगृहेण तस्मै नमन्ति उदारस्थभावाय तस्मै नमन्ति उदारस्थभावाय योगनिद्रावसानो विकसत् नलिनेक्षणाय सो अहं समस्तजगतां सृहृदेको आत्मा सत्येन यत् मृडयति भगवान् भगेन सो अहम् समस्त जगतां सृहृदेको आत्मा सत्येन सन् मृडयति भगवान् भगेन सो अहम् समस्त जगतां सृहृदेको आत्मा सत्येन यन् मृडयति भगवान् भगेन तेनैव मे दृशं मनुस्पृशत्वाद् यथाहं स्रक्षामि पूर्वो वदीदं प्रणतो प्रियो असौ सो अहं समस्त जगतां सृहृदेको आत्मा सत्येन यन् मृडयति भगवान् भगेन तेनैव मे दृशं मनुस्पृशत्वात् तेनैव मे दृशं मनुस्पृशतात् यथाहो स्रक्षामि पुरभवदीदं प्रणतो प्रियो असु सो अहं समस्तजगतां सृहृदेको आत्मा सत्येन यन् मृयति भगवान् भगेन तेनैव मे दृशं अनुस्वस् स्पृतात् तेनैव मे दृशम् अनुस्पृशा सो अहं समस्तजगतां सृहृदेको आत्मा सत्येन यन् मृयति भगवान् भगेन तेनैव मे दृशम् अनुस्पृत्वात् अजाथाहं स्रक्षामि पूर्ववद् इदं प्रणतो प्रियो असौ सो अहं समस्त जगतां सृहृदेको आत्मा सत्येन यन् मृडयति भगवान् भगेन तेनैव मे दृशम् अनुस्पृतात् यथाहं स्रक्षामि पूर्ववत् इदं प्रणतो प्रिय असौ एषो प्रपन्नवरदो रमयात्मशक्त्या यद्यद् करोषीति
गृहीत गुणावतारः तस्मिन् स विक्रममिदं सृजतो योऽपी चेतो जुञ्जीत कर्म समलञ्च यथा विजह्याम् एषो प्रपन्न वरदो रमयात्मशक्त्या यद्याद् करिष्यति गृहीत गुणावतारः तस्मिन् स विक्रममिदं सृजतोऽपि चेतो जुञ्जीतो कर्म समलञ्च यथा विजह्याम् नाभिरदादिहो सतोऽम्बसि नाभिरदादिहो सतोऽम्बसि यस्सो पुरुषविज्ञानशक्तिरहोमासनम् अनन्तशक्ति नाभिरदादिहो सतोऽम्बसि यस्सो पुंसो विज्ञानशक्तिरहोमासमनन्तशक्ति रूपं विचित्रमिदमस्सो बिभृण्णतु रूपं विचित्रमिदमस्सो बिभृण्णतु मे मारिरिष्ठिष्टो निगमस्यो गिरां विसर्गः नाभिरदादिहो सतो नाभिरदादिहो नाभिरदादिहो सतोऽम्बसि जस्सु पुंसो विज्ञानशक्तिरहोमासनम् अनन्तशक्तिः नाभिरदादिहो नाभिरदादिहो सतोऽम्बसि यस्सु पुंसो विज्ञानशक्तिरहोमासम् अहोमासम् अनन्तशक्तिः नाभिरदादिहो सतोऽम्बसि यस्सु पुंसो विज्ञानशक्तिरहोमासम् अनन्तशक्तिः रूपं विचित्रमिदमस्सो बिभृण्णतु मे मा रिदिष्टिष्ट निगमस्सु गीरां विसर्गः सोऽसौ अदभ्रकरुणो भगवान् सोऽसौ अदभ्रकरुणो भगवान् बिभृद्धो प्रेमोऽस्पितेन नयनाम्बुरो बुरहं विजृम्भन् सोऽसौ अदभ्रकरुणो भगवान् सोऽसौ अदभ्रकरुणो भगवान् बिभृद्धो प्रेमोऽस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थायो विश्वविजायो च नो निषादं मध्वा गिरापनयतात् पुरुषः पुराणः श्रीमित्रोवाच स्वसम्भवं निशम्मैवं श्रीमित्रोवाच स्वसम्भवं निशम्मैवं तपो विद्यासमाधिभिः यावन्मनो वचुः स्तुत्या विरुराम साक्षिन्नवत् अथाभिप्रेतोऽन्वीक्षो ब्रह्मणो मधुसूदनः विषन्नो चेतः चेतसस्तेन कल्पोव्यतिकराम्बसा अथाभिप्रेतोऽन्वीक्षो ब्रह्मणो मधुसूदनः विषन्नचेतसस्तेन कल्पोव्यतिकराम्बसा लोको संस्थानो विज्ञानात्मनो परिखिद्धतः तमहागाधया वाचा तमहागाधाया वाचा कस्मलं स्मयन् निभो श्री भगवान् वाचो मा वेदगर्भो गास्रन्दीं सर्गो उद्यमं मा बहु तन्मयापादितं हि अग्रे यन्मां प्रार्थयेति भवान् श्रीभगवान्वाच मा वेदगर्भो गास्रन्दीं सर्गो उत्तमं मा बहु तन्मयापादितं हि अग्रे यन्मां प्रार्थयते भवान् भूयस्तं तपो अत्तिष्ठो विद्यां चैव मदाश्रयम् ताभ्याम् अन्तर्हृदि ब्रह्मन् लोकानो द्राक्षसि अपावृतम् भूयोस्त्वं तपोत्तिष्ठो विद्वान् चैव मदाश्रयम् ताभ्याम् अन्तर्हृदि ब्रह्मन् लोकानो द्राक्षसि अपावृतान् त
ततो आत्मनि लोके च भक्ति युक्तः समाहितः ततो आत्मनि लोके च भक्ति युक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन्मयि लोकांस्त्वमात्मनः जदातु सर्वभूतेषु जदातु सर्वभूतेषु दारुषु अग्निमेव स्थितं प्रतिचक्षितमां लोको जह्यात् तर्हि एव कस्मलं यदा रहितमात्मनं भूतेन्द्रियो गुणाशयैः स्वरूपेण मयोपेतं पश्यन् सराज्यमृच्छति नानाकर्मवितानेन प्रजा बहुवीः शिक्षतः नात्मावोऽसीदति अस्मिंस्ते नात्मावोऽसीदत्वे अस्मिंस्ते वर्षियानो मदनोग्रह ऋषिम् आद्यं न बध्नाति पपीयांस्त्वां रजोगुणः यन्मनो मयि निबध्यं प्रजः संसृजतो ओपिते ऋषिमाद्यं न बध्नाति ऋषिम् आद्यं न बध्नाति पापीयांस्त्वां रजोगुणः जानमनो मयि निबध्यं प्रजः संसृजतो ओपिते ज्ञातो अहं भवता त्वाद्वत् दुर्विज्ञोऽपि देहिनां जन्मां त्वं मन्नसि अयुक्तं भूतेन्द्रियो गुणात्मभिः तुभ्यां मद् विचिकित्सयात्मन आत्मा तुभ्यां मद् विचिकित्सयाम् आत्मा तुभ्यं मद् विचिकित्सयात्मा मे दर्शितो अवहि नालेन सलिले मूलं पुष्करस्य विचिन्वतः जच्च कर्थाङ्गो मत्स्तोत्रं मत्कथाभूद्दयाङ्कितं यद्वा तपसि ते निष्ठा स एषो मदनुग्रह जच्च कर्थाङ्गो मत्स्तोत्रं मत्कथाभूद्दयाङ्कितं यद्वा तपसि ते निष्ठा स एषो मदनुग्रहो प्रीतो अहम् अस्तु भद्रं ते लोकानां विजयच्छया अस्तोषी गुणोमयं निर्गुणं मानुवर्णयन प्रीतो अहम् अस्तु भद्रं ते लोकानां विजयच्छया जद् अस्तोषीर्गुणमयं निर्गुणं मानुर्वर्णयन् ज एतेन पुमान् नित्यं स्तुत्या स्तोत्रेण मां भजेत् तस्यासु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा योगैर्दानैर्योगैर्समाधिना राध्यं निःश्रेयसं पुंसां मत्प्रीतितस्तु मतं पूर्तेन तपसा योगैर्दानैर्योगैर्समाधिना राध्यं निःश्रेयसं पुंसां मत्प्रीतिस्त्वत्तुभृद्मतं पूर्तेन तपसा योगैर्दानैर्योगैर्समाधिना राध्यं निःश्रेयसं पुंसां मत्प्रीतिस्त्वत्तुभृद्मतं अहम् आत्मात्मनम् अहम्
अहम आत्मात्मनम धातः पृष्ठः स्वं प्रयोसामपि ततो मयि रतिं कुर्यात् देहादेर्यत् कृते प्रियः सर्वदेवो मयि नेदम् सर्वदेवो मयि नेदम् आत्मनम् आत्मात्मो योनिना प्रजहा श्रीयो यथा पूर्वं यस्यो मयि अनुसेरति श्रीमैत्रुवाच तस्मा एवं जगत्सृष्टे श्री भगवान तस्मा एवं जगत्सृष्टे प्रधान पुरुषेश्वरः वैज्येदं सेन रूपेण कंजनाभो स्थिरोदधे इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां तृतीय स्कंधे विदुरो मैत्रेय संवादे पद्वद्भवे ब्रह्मस्तवो नाम नमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे तृतीय स्कंधे दशमोऽध्यायः श्री विदुरुवाच अंतर्हिते भगवती ब्रह्मा लोक पितामह प्रजहा ससर्ज कतिधा दैहिकी मानसीर विभु जे च मे भगवन् स्पृष्ट्वा स्त्वयि अर्था बहुवित्तम तानो वदस्वानुपूर्वेण छिन्दीन सर्वसंशयान। श्री सुतोवाच एवं संचोदितस्तेन खत्रा कौशा रविर्मुनिः प्रीतः प्रत्याहुतान प्रश्नान हृदि स्थानथो भार्गव। श्रीमत्रवाच विरिञ्चयोऽपि तथा चक्रे दिव्यो दिव्यं वर्षशतं तपः आत्मन्यात्मनम् आवेश जथा हो भगवान् अजः तद्विलक्याब्जो सम्भूतो वायुनां यद् अधिष्ठितः पद्मम् अम्बश्च तत्कालकृतविरजेन कम्पितम् तपसा हि एधमानेन विद्या च्वात्मो संस्थया बिभ्रिद्धो विज्ञान बलो नपतत् वायुं सहाम्बसा तद्विलक्यो वियद्व्यापी पुष्करं यद् अधिष्ठितम् अनेन लोकान् प्राग्लीनान् कल्पितास्मि इति अचिन्तयत् पद्मकोशं तदाविश्यो भगवत्कर्मचोदितः एकं व्यभाक्षी दुरुधा स्त्रीधा भाव्यं दिशप्तधा पद्मकोशं तदाविश्यो भगवत्कर्मचोदितः एकं व्याभाङ्क्षित् उरुधा त्रिधा भाव्यं त्रिशप्तधा पद्मकोशं तदा विश्वो भगवत्कर्मचोदितः एकं व्याभाङ्क्षित् उरुधा त्रिधा भाव्यं त्रिशप्तधा एतावानो जीवलोकस्य संस्थाभेदः समाहृतः धर्मस्य हि अनिमित्तस्य विपाकः परमेष्टि असौ। श्री विदुर्वाच जदाथो बहुरूपस्य हरेरद्भूतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयो न प्रभो। श्रीमत्रवाचो गुणो व्यतिकराकरो निर्विशेषो अप्रतिष्ठितः पुरुषस्तदुपादानाम् आत्मनं लीलया अश्रियत्। श्रीमत्रवाचो
गुणो व्यति करा करो, गुणो व्याति करा करो, निर्वे निर्विशेषो अप्रतिष्ठितः पुरुषः स्तदुपाधानाम् आत्मनम् लीलया सृजत् विश्वं वै ब्रह्म तन्मात्रम् विश्वं वै ब्रह्म तन्मात्रम् संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेन व्याप्तमूर्तिना यथेदानीं तथा चाग्रे पश्चाद् ओपि एतादिदृशम् सर्गो नवो विदस्तस्यो प्राकितो विकृतस्तु यः कालो द्रव्यो गुणैरसो त्रिविधः प्रतिसंक्रमः सर्गो नवो विदस्तस्यो प्राकितो विकृतस्तु यः कालो द्रव्यो गुणैरस्यो त्रिविधः प्रतिसंक्रम आद्यस्तु महतो सर्गो गुणो वैषम्यात् आत्मनः द्वितीयस्तु अहमो यत्रो द्रव्यज्ञानो क्रियोदयः भूतसर्गोस्तृतीयन्तु भूतसर्गोस्तृतीयन्तु तन्मात्रो द्रव्यो शक्तिमान् चतुर्थो इन्द्रियः सर्गो यस्तु ज्ञानो क्रियात्मकः वैकारिको देवसर्गो पञ्चमो जन्मयं मनः षष्ठस्तु तमसः सर्गो यस्तु अबुद्धिकृतः प्रभु षडिमे प्राकितः सर्गः षडिमे प्राकितः सर्गः सौड़िमे प्रकृतः सर्गा वैकेत्वानोपि मे शृणु रजो भाजो भगवतु लीलेयं हरिमेधस षडिमे प्राकृतः सर्गा वैकेत्वानोपि मे शृणु रजो भाजो भगवतु लीलेयं हरिमेधस सप्तमो मुखो सर्गस्तु सप्तमो मुख सर्गस्तु षडोविदस्तु यांच ज सप्तमो मुख सर्गस्तु षडोविदस्तु यांच जांच ज सप्तमो मुख सर्गस्तु षडोविदस्तु शांच य सप्तमो मुख सर्गस्तु सरोवीदः तस्तु शांचज वनस्पत्योषधीलता वनस्पत्योषधीलता त्वक्सारा विरुधो द्रुमः उत्स्रोतः उत्स्रोतसः स्तमः प्रायः उत्स्रोषोः उत्स्रोषो तमः प्रायः उत्स्रोतोषो उत्स्रोतोषः तमः प्रायः अन्तःस्पर्शः विशेषिणः तिरश्चाम अष्टमः सर्गो सो अष्टाविंशाद्विधो मतः अविदो भूमितः मसो घ्राणञ्चाज्ञा हृदि हृद्वेदिनः तिरश्चामोऽष्टमः सर्गो सो अष्टो विंशोद्विधो मतः अविदो भूरितमसो घ्राणज्ञा हृद्वेदिनः तिरश्चामष्टमः सर्गो सो अष्टाविंशद्विदो मतः अविदो भूरितमसो घ्राणज्ञा हृद्वेदिनः गौरजो महिषः कृष्णः सुकरो गवयो रुरु दिशाफा पशवश्चेमे अभिरुष्टश्च सप्तमो ख
खरो अश्व अश्वतरो गौरा सर्वश्च मौरी तथा एते चैको सपह खत्तः श्रीणु पंच नखान पशून श्वा श्रृगालो ब्रिको व्याघ्रो मार्जारो शशशल्लको सिंह कुपीर्गजो कुर्मो गोधा चमकरादयो कंको गृद्धो बकसेनो भासो भल्लूकबर्हिणः हंसो सारसो चक्रहवो काकोल्लुकादयो खगः अर्वाकोस्रतस्तु नवमः खत्रोरेको विदो नृणां रजोऽधिकः कर्मपरा दुःखी च सुखमानिनः वैक्रीतः स्त्रयो एवैते देवसर्गश्च सत्तम वैकारिकास्तु य प्रोक्तो कौमारस्तु भयात्मकम् वैकेत्वास्त्रयो एवैते वैकृतास्त्रयो एवैते देवसर्गश्च सत्तम वैकारिकस्तु य प्रोक्तो कौमारास्तु भयात्मकः देवो सर्गोश्चाष्टविधो देवसर्गश्चाष्टविधो विबुधः पितरो सूरः गन्धर्वाप्सरसो सिद्ध्या यक्षरक्षांसि चारणः भूतो प्रेतो पिशाचाश्चो विद्धरः किन्नरादयो दशैते विदुराख्यातः सर्गास्ते विश्वश्रीकृतः अतः परम प्रवक्षामि वंशानमंतर मनन्मन्नन्तराणि च एवं रजः प्लुतः स्रष्टा कल्पादिषु आत्मो भूर्हरिः सृजति अमोघसंकल्पो सृजत्यमोघसंकल्पो आत्मैवात्मानमात्मना एवं रजः प्लुतः स्रष्टा कल्पादिषु आत्मो भूरु आत्मभूर्हरिः सृजति अमोघो संकल्पो आत्मैवात्मनमात्मना इति श्रीमद्भागवते महापुराणे परमहंससंहितायां वैयासिक्यां तृतीयस्कन्धे विदुरो मैत्रेय संवादे तत्यानुत्पत्तिका उत्पत्तिक्रमो नाम दशमोऽध्यायः समाप्तः।